Synopsis of the Gita, Chapter 1, entitled The Yoga of Dejection of Arjuna. Verse 1 to 11 describes description of the principal warriors on both sides with the fighting qualities. Verse 12 to 19 describes about blowing of conches by the warriors on both sides. Verse 20 to 27 describes Arjuna observes the warriors drawn up for the battle. Verse 28 to 47 describes about the overwhelmed by infatuation. Arjuna gives expression of his faint-hearted tenderness, grief. For the easy learning of the shlokas, each shloka would be repeated twice. Students could listen once and chant along during the second time. अथ प्रथमोऽध्यायः धृतराष्ट्रौवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकम् यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वास भीमार्जुनसमायुधि युधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित्कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोध द्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च
भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामाविकर्णश्च सौमिदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धपितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च प्रणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत् ततः श्वेतैर्हवैरुक्ते महति स्यन्दने स्थितो माधवः पाण्डवाश्चैव दिव्यौ शङ्खौ प्रदद्मतुः पाञ्चजन्यं हृषीकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सह देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च
सात्यकिश्चापराजितः सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपथे सौभद्रश्च महाबाहु शङ्खान् दद्मौ पृथक् पृथक् सघोषो धात्रराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धात्रराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पादे धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षम् कुरु वृद्धपितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च प्रणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत् ततः श्वेतैर्हवैरुक्ते महति स्यन्दने स्थितो माधवः पाण्डवाश्चैव दिव्यौ शङ्खौ प्रदद्मतुः पाञ्चजन्यं हृषीकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खम् भीमकर्मावृकोदरः
भीमकर्मा वृकोदरः अनन्तविजयं राजा अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः कुन्तीपुत्रो युधिष्ठिरः नकुलः सह देवश्च नकुलः सह देवश्च सुघोषमणिपुष्पको सुघोषमणिपुष्पको काश्यश्च परमेश्वासः काश्यश्च परमेश्वासः शिखण्डी च महारथः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपथे सर्वशः पृथिवीपथे सौभद्रश्च महाबाहु सौभद्रश्च महाबाहु शङ्खान् दद्मौ पृथक् पृथक् शङ्खान् दद्मुः पृथक् पृथक् सघोषो धात्रराष्ट्राणां सघोषो धात्रराष्ट्राणां हृदयानि व्यधारयत् हृदयानि व्यधारयत् नभश्च पृथिवीं चैव नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा अथ व्यवस्थितान् दृष्ट्वा धात्रराष्ट्रान् कपिध्वजः धात्रराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पादे प्रवृत्ते शस्त्रसम्पादे धनुरुद्यम्य पाण्डवः धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् ऋषिकेशं तदा वाक्यम् इदमाह महीपते इदमाह महीपते अर्जुन उवाच अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत निमित्तानि च पश्यामि निमित्तानि च पश्यामि विपरीतानि केशव विपरीतानि केशव न च श्रेयोनुपश्यामि न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो येषामर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च राज्यं भोगा सुखानि च
त इमेव स्थिता युद्धे त इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च प्राणां त्यक्त्वा धनानि च आचार्याः पितराः पुत्राः आचार्याः पितराः पुत्राः तथैव च पितामहाः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः मातुलाः श्वशुराः पौत्राः शालाः सम्बन्धिनस्तथा शालाः सम्बन्धिनस्तथा एतां न हन्तुमिच्छामि एतां न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य अपि त्रैलोक्यराज्यस्य अपि त्रैलोक्यराज्यस्य हेतोः किं नु मही कृते हेतोः किं नु मही कृते निहत्य धात्रराष्ट्रान्ना निहत्य धात्रराष्ट्राम्ना काः प्रीतिः स्याज्जनार्दन काः प्रीतिः स्याज्जनार्दन पापमेवाश्रयेदस्मान् पापमेवाश्रयेदस्मान् हत्वैतानातायतायिनः हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुम् तस्मान्नार्हा वयं हन्तुम् धात्रराष्ट्रान् स्वबान्धवान् धात्रराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा स्वजनं हि कथं हत्वा सुखिनः स्याम माधव सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति यद्यप्येतेन पश्यन्ति लोभोपहतचेतसः लोभोपहतचेतसः कुलक्षयं कृतं दोषं कुलक्षयं कृतं दोषं मित्रदोहे च पातकम् मित्रदोहे च पातकम् कथं न ज्ञेयमस्माभिः कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुम् पापादस्मान्निवर्तितुम् कुलक्षयं कृतं दोषं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् धर्मे नष्टे कुलं कृत्स्नम् धर्मोऽभिभवत्युत धर्मोऽभिभवत्युत
अधर्माभिभवात् कृष्णा अधर्माभिभवात् कृष्णा प्रदुष्यन्ति कुलस्त्रियः प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः जायते वर्णसङ्करः संकरो नरकायैव संकरो नरकायैव कुलघ्नानां कुलस्य च कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां पतन्ति पितरो ह्येषां लुप्तपिण्डोदकः क्रियाः लुप्तपिण्डोदकक्रियाः दोषैरेते कुलघ्नानां दोषैरेते कुलघ्नानां वर्णसङ्करकारकैः वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणाम् उत्सन्नकुलधर्माणाम् मनुष्याणां जनार्दन मनुष्याणां जनार्दन नरके नियतं वासो नरके नियतं वासो भवतीत्यनुशुश्रुमा भवतीत्यनुशुश्रुमा अहो बत महत्पापम् अहो बत महत्पापम् कर्तुं व्यवसिता वयं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः अशस्त्रं शस्त्रपाणयः धात्रराष्ट्रारणे हन्यो धात्रराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् धात्रराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् एवमुक्त्वार्जुनः सङ्ख्ये एवमुक्त्वार्जुनः सङ्ख्ये रतोपस्थ उपाविशत् रतोपस्थ उपाविशत् विसृज्य सशरं चापं विसृज्य सशरं चापं शोकसंविघ्नमानसः शोकसंविघ्नमानसः सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये एवमुक्त्वार्जुनः सङ्ख्ये रतोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रतोपस्थ उपाविशत् विसृज्य सशरं चापं
शोकसंविघ्नमानसः ॐ तत्सदिति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः ॐ तत्सत् ॐ श्रीपरमात्मने नमः ॐ श्रीपरमात्मने नमः. Thus in the Upanishad sung by the Lord, the science of Brahma, the scripture on yoga, the dialogue between Sri Krishna and Arjuna, and the first chapter entitled The Yoga of Direction of Arjuna. It's called Arjuna Vishada Yoga.